ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तस्त्रीलिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 11 पाठः गतपाठः प्रवृत्तः। अस्मिन् 11 पाठे सर्वादौ तावत् तत्र प्रियाः तिस्रः यस्य सः प्रियति सा इति प्रियतिसृ शब्दस्य उदाहरणानि दृष्टवन्तः। तत्र मूलतः त्रिशब्दः इकारान्तः भवति। सः शब्दः समासशक्तिकारणात् कथम् अर्थान्तरेपि प्रयोक्तुं शक्यः, लिङ्गान्तरेपि प्रयोक्तुं शक्यः, समस्तपदत्वात् इति काचित् विशिष्टा व्यवस्था प्रसङ्गानुरोधेन ग्रन्थकारेण अस्माकं कृते बोधिता। तत्र प्रियतिसा इति प्रयोगस्तु विगतपाठे एव साधितः आसीत्। तत्सम्बन्धीनि अन्यानि अपि रूपाणि तत्र साधितानि। तत्र प्रियतिस्रौ, प्रियतिस्रः, प्रियतिस्रम् इत्यादीनि सर्वाणि अपि रूपाणि तत्र साधितानि। ततश्च तत्र तन्नाम नपुंसकलिङ्गे अपि विचारः कृतः। तत्र नाम त्रिशब्दः नपुंसकलिङ्गे यदा इकारान्तः भवति तदा कः विशेषः तदपि तत्र उक्तं। तत्र उक्तं यत् प्रियाः तिस्रः यस्य कुलस्य तत् कुलं प्रियत्री इति भवति। तत्र सिद्धान्तः प्रतिपादितः यत् स्वमोर्लुकालुप्तत्वेन प्रत्ययलक्षणाभावात् न तिस्रादेशः, प्रत्ययलक्षणस्य अभावद्वारा तत्र तिस्रादेशः न भवति इति। अतः नलुमताङ्गस्य इति तत्र प्रवर्तते। अतः प्रियत्री इति नपुंसकलिङ्गे प्रयोगः भवति, तिस्रादेशो न भवति इति भावः। परन्तु तत्रैव पक्षान्तरमपि दृष्टं। किं तद् इति चेत् नलुमताङ्गस्य इति निषेधस्य अनित्यत्वात् पक्षे प्रियतिसृ एवं खलु। नाम सः निषेधः अनित्यः, नाम लक्ष्यानुसारेण एव प्रवर्तते। अतः पक्षे तत्र तिसृ इति आदेशः भवत्येव यत्र तस्य नलुमताङ्गस्य इत्यस्य शास्त्रस्य प्रवृत्तिः न भवति तस्मिन् पक्षे। अतः तत्र प्रियतिसृ, प्रियतिसृणी, प्रियतिसृणि इत्यादीनि रूपाणि भवन्ति। पक्षे च कानि रूपाणि भवन्ति तानि सर्वाणि अस्माभिः विस्तरेण गतपाठे चर्चितानि। तत्र उक्तं यत् रत्वात् पूर्वप्रतिषेधेन नुम् भवति। तत्र भाष्यप्रामाण्यं पुरस्कृत्य अत्र अचिरऋतः इति अपेक्षया नुमेव तत्र भवति। अतः प्रियतिसृणी, प्रियतिसृणि इति इमानि रूपाणि साधितानि। तृतीयादिषु तु प्रियतिसृ इत्यत्र प्रियत्री इत्यत्र तृतीयादिषु परतः तत्र उक्तं तृतीयादिषु वक्ष्यमाणपुंवदभावविकल्पात् पर्यायेण नुम्रभावौ, नाम पर्यायेण एतौ नुम्रभावौ भवतः इति तत्र उक्तम्। अतः प्रियतिसृणा इत्यपि प्रयोगः भवति, प्रियतिस्रा इत्यपि प्रयोगः भवति। नाम नुमः पक्षे प्रियतिसृणा इत्यादयः प्रयोगाः भवन्ति। तदभावपक्षे तु अजादिविभक्तौ परतः प्रियतिस्रा इत्यादयः प्रयोगाः भवन्ति। अन्यानि च सर्वाणि अपि रूपाणि अस्माभिः तत्र विस्तरेण सर्वासु विभक्तिषु सर्वेषु च वचनेषु चर्चितानि। तत्र सविस्तरं विमर्शः कृतः। ततः इकारान्त स्त्रीलिङ्गप्रपञ्चन सन्दर्भे अग्रिमः शब्दः तत्र इकारान्तेषु पठितः द्वि इति। तत्र उक्तं द्वे अत्वे सति आप् इति। अतः आपि सति ततः औ प्रत्ययः तस्य औ आपः इत्यनेन शी इति आदेशः, ततः गुणे च सति द्वे द्वे इति रूपद्वयं साधितम्। अन्यासु विभक्तिषु क्रमशः द्वाभ्यां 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 द्वयोः द्वयोः इत्यादीनि रूपाणि अपि अस्माभिः ससूत्रं तत्र साधितानि। एवञ्च
तत्र द्विशब्दपठनेन तत्र अस्माभिः इकारान्तस्त्रीलिङ्गशब्दानां विषये कश्चन विशेषः तत्र पठितः। ततश्च तत्र अग्रे अस्माभिः दीर्घेकारान्तानां शब्दानां नाम ईकारान्तानां शब्दानां विषये तत्र पठनम् आरब्धम् आसीत्। सर्वादौ गौरीशब्दः स्वीकृतः। दीर्घ ईकारान्तः भवति गौर इति शब्दात्, नाम सः शब्दः गौरादिगणे पठितः इति कृत्वा षिद्गौरादिभ्यश्च इत्यनेन ङीषि सति गौरी इति प्रयोगः तत्र सिद्धः भवति इति तत्र गौरी इति प्रयोगं पुरस्कृत्य वयं तत्र प्रयोगं पठितवन्तः। नाम प्रथमाविभक्तेः एकवचनस्य रूपाणि तत्र दृष्टवन्तः। गौरी गौर्यौ गौर्यः इति तत्र द्विवचने दीर्घाद्यस्य इत्यनेन पूर्ववर्णदीर्घस्य निषेधः भवति। अतः तत्र गौर्यौ यणि सति गौर्यौ इत्येव रूपं भवति। बहुवचने अपि दीर्घाद्यस्य इत्यनेन पूर्ववर्णदीर्घस्य निषेधे सति यणः सावकाशत्वेन यणि च सति तत्र गौर्यः इति इमानि रूपाणि क्रमशः अस्माभिः तत्र साधितानि। एवञ्च इमानि रूपाणि अस्माभिः गतपाठे ईकारान्तस्त्रीलिङ्गशब्दानां सन्दर्भे पठितानि। एतावान् विषयः अस्माभिः गतपाठे पठितः। अधुना तावत् अजन्तस्त्रीलिङ्गप्रकरणस्य अस्य अस्माकं क्रमे तत्र 12 पाठः आरब्धः भवति। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः तावत् इत्थम् आसीत्। गौर्यौ इति दीर्घाद्यसि च इति पूर्वसवर्णदीर्घनिषेधे यणिति भावः, गौर्य इति दीर्घाद्यसि च इति पूर्वसवर्णदीर्घनिषेधे यणिति भावः इति इमाः पङ्क्तयः गतपाठस्य अन्ते अस्माभिः पठिताः। प्रथमविभक्ति तत्र साधिता। इदानीं तावत् दीर्घ ईकारान्तस्य शब्दस्य गौरी इत्यस्य तत्र सम्बोधने विशेषः द्रष्टव्यः वर्तते। यद्यपि बहुश्रेयसी इत्यादीनां शब्दानां साधनवेलायां तत्र अजन्तपुल्लिङ्गप्रकरणे अस्माभिः विस्तरेण चर्चा कृता, तथापि अत्र क्रमशः क्रमानुसारेण तत्र सम्बोधनविषये विशेषम् अग्रे कथयन् अस्ति। व्याख्याता तत्र इङ्गितं करोति नदीकार्यं, मूले पश्यन्तु नदीकार्यम् इत्युक्तम्, अर्थात् सम्बोधनम् अस्ति। हे गौरी इत्यस्मात् शब्दात्, नाम गौरी इत्यस्मात् शब्दात् सुप्रत्ययो भवति। तत्र नदीकार्यं किमिति चेत् कथयति अग्रे व्याख्याता स्मारयन् अस्ति। अम्बार्थनद्योर्ह्रस्वः, समीचीनम्। आनद्याः ह्रस्वनद्यापोनुटु ङेनां नद्यां नीभ्यः इति विहितमित्यर्थः। नाम इति इमानि कार्याणि अस्माभिः पूर्वं पठितानि वर्तन्ते इति भावः। यूस्त्याख्यौ नदी इत्यनेन च नदीत्वं गौरी इत्यस्य शब्दस्य भवति। कथयति बहुश्रेयसीवत्, यथा बहुश्रेयसी इति शब्दः खलु सिद्ध्यति, तद्वत् गौरी इत्येव शब्दः तत्र सिद्ध्यति इति एषः कथयति। समीचीनं। तर्हि तत्र तदेव सम्बोधने रूपं दत्तमस्ति मूले पश्यन्तु। हे गौरी, सम्यक्। हे गौरी सु इत्यवस्थायाम् अम्बार्थनद्योर्ह्रस्वः इत्यनेन सूत्रेण नदीसंज्ञकस्य अस्य ह्रस्वः भवति, स च अन्त्यस्य स्थाने भवति। अर्थात् ईकारस्य स्थाने ह्रस्वः इकारः आगच्छति। अतः हे गौरी इति तत्र रूपं सिद्धं भवति। समीचीनं। ततः तत्र हे गौरी सु इत्यवस्थायां तदेव एङ्घ्रस्वात् सम्बुद्धेः इत्यनेन सोरलोपः भवति, हे गौरी इति सिद्ध्यति। समीचीनं। ततः
अग्रे द्विवचने हे गौर्यौ, बहुवचने हे गौर्यः इति प्रथमावदेव रूपाणि भवन्ति। मूले कथयति गौर्यै इत्यादि। अन्यानि अपि रूपाणि अत्र ज्ञेयानि। तृतीयाविभक्तेः एकवचने तत्र गौर्या, द्विवचने गौरीभ्यां, बहुवचने गौरीभिः, तृतीयाविभक्तेः एकवचने तु यण् भवति तावदेव। चतुर्थीविभक्तेः एकवचने कथयति तत्र मूले कथयति गौर्यै इत्यादि, नाम तत्र तदेव आणनद्याः इत्यनेन आडागमः भवति ङेः, नदीसंज्ञकात् परतः ङे इत्यस्य। तर्हि गौरी ए इत्यवस्थायाम् ए इत्यस्य आडागमः गौरी आ ए, ततः तत्र गौरी आ ए इत्यवस्थायां सवर्णदीर्घः भवति, नैव वृद्धिः भवति आटश्च इत्यनेन गौरी ऐ, तदनन्तरं यण भवति गौर्यै इति रूपं सिद्धं भवति। सम्यक्। ततः द्विवचने गौरीभ्यां, बहुवचने भ्यसि सति गौरीभ्यः, पञ्चमीविभक्तेः एकवचने गौर्याः इति रूपं भवति। गौरी ङस्, गौरी अस्। आणनद्याः इत्यनेन आडागमः गौरी आ अस्, आटश्च इत्यनेन वृद्धिः गौरी आस्, यण गौर्यास्, सस्यरुत्वविसर्गे सति गौर्याः इति रूपं सिद्धं भवति। द्विवचने गौरीभ्यां, बहुवचने गौरीभ्यः, भ्यामि भ्यसि सति च क्रमशः एते रूपे तत्र भवतः। सम्यक्। ततः तत्र षष्ठीविभक्तेः एकवचने, पञ्चमीविभक्तेः एकवचनवदेव रूपे भवतः गौरी गौर्याः इति एकमेव रूपं भवति, गौर्याः। ततः द्विवचने ओस् प्रत्ययः परतः भवति, तत्र तु आटः प्रसङ्गः नास्ति, अतः तत्र सामान्येन यणेव भवति। गौरी ओस् गौर्योस्, गौर्योः इति रूपं सिद्धं भवति। बहुवचने तावत् ह्रस्वनद्यापौनुडित्यनेन नुडागमः भवति। गौरी नाम पर्जन्यवल्लक्षणप्रवृत्त्या नाम इत्यनेन दीर्घे गौरीनाम् अट्कुवाङ्नं व्यवायेपि इत्यनेन चरणत्वे गौरीणाम् इति रूपं तत्र भवति। समीचीनं। ततः तत्र अग्रे उच्यते नाम गौरीणाम् इति षष्ठी बहुवचने सिद्धं खलु। सप्तम्यां पश्यामः गौर्यां, तत्र गौरीशब्दात् ङि प्रत्ययः, तत्र ङेरां नद्यां निभ्यः इत्यनेन आं भवति, ङेः स्थाने आं भवति, तस्य आडागमः गौरी आ आं, वृद्धिः गौरी आं यण गौर्याम् इति रूपं तत्र सिद्धं भवति। समीचीनं। ततः द्विवचने गौर्योः इत्येव रूपं भवति, बहुवचने तु सुप्रत्ययः भवति, गौरी सु, तस्य तत्र षत्वं भवति गौरीषु इति रूपं तत्र सिद्धं भवति। समीचीनं। ततः तत्र अग्रे कथयति इत्यादि एतदनन्तरं कथयति एवं वाणीनद्यादयः, व्याख्याता अपि कथयति एवं वाणीनद्यादय इति। वाणी नदी इत्यादयः शब्दाः अपि एवमेव साधनीयाः इति भावः। वाणीशब्दविषये व्याख्याता किञ्चित् कथयन् अस्ति, कथयति पश्यन्तु। वणशब्दे एवं खलु शब्दार्थकः अयं धातुः भवति। वणशब्दे वण्यते शब्द्यते इति वाणी, या शब्द्यते अथवा या वण्यते, वण्यते अर्थात् शब्द्यते, सा वाणी भवति। तत्र इम्बपादिभ्यः इति वाणी वण इत्यस्मात् शब्दात् इञ इति प्रत्ययः भवति, कृतप्रत्ययः, अतः वण इ आदि तत्र उपधावृद्धिः वाण इ, वाणी वाणी इति ह्रस्व इकारान्तत्वे सति तत्र कथयति कृदिकारादक्तिनः इति ङीष्। तत्र अग्रे अस्माभिः पठिष्यते कृदिकारादक्तिनः, स्त्रीप्रत्ययप्रकरणे वार्तिकमिदं पठिष्यते, तेन ङीष् भवति वाणी ई, सवर्णदीर्घे सति वाणी इति रूपं सिद्धं भवति। सम्यक्। यथा गौरीशब्दस्य रूपाणि साधितानि तद्वत् वाणी वाण्यौ वाण्याः इत्यादीनि रूपाणि अपि सिद्ध्यन्ति।
नदट् नदी इत्यस्य विषये कथयन् अस्ति। नदट् मूले उक्तं खलु वाणी नद्यादयः, तर्हि नदी इत्यस्यापि प्रसङ्गानुरोधेन किञ्चित् व्युत्पत्तिं परिचाययन् अस्ति कः व्याख्याता। कथयति नदट् इति पचादौ पठितात्, पचादिगणे अयं शब्दः पठितः भवति नदट् इति। टित्वात् नाम टित्वात् प्रकृते ङि प्रत्ययो भवति इति। नदट् इति टित् भवति, अतः टित्वात् टिड्ढाण इत्यनेन ङि भवति नद ई, यस्य च इत्यनेन आलोपः नद् ई नदी एवं खलु इति सिद्धं भवति। ततः उपरि अपि वाणी इ इत्यत्रापि यस्य च इत्यनेन इकारस्य लोपः अवगन्तव्यः, वाणी इति सिद्ध्यति। अत्रापि नदी इति सिद्ध्यति। तर्हि नदी नद्यौ नद्यः इत्यादीनि गौरीशब्दवदेव रूपाणि भवन्ति। कथयति आदिना नाम मूले आदि इत्युक्तं खलु वाणी नद्यादयः। कथयति कर्त्री-दण्डिनी इत्यादि संग्रहः। कर्त्री इति शब्दः, कर्त्री कर्त्र्यौ कर्त्र्यः, कर्त्रीं कर्त्र्यौ कर्त्रीः इत्यादीनि रूपाणि तत्र भवन्ति इति भावः। गौरीशब्दस्य द्वितीयापि दृष्टा वा अस्माभिः, गौरीं गौर्यौ गौर्यः गौरीः इति प्रायः न दृष्टा, यद्यपि किमपि नास्ति तत्र, सिद्धमेव तत्। अं भवति, अमि परतः पूर्वरूपं भवति, गौरीम् इति सिद्ध्यति। द्विवचने तु प्रथमा-द्विवचनवदेव, बहुवचने तत्र प्रथमयोः पूर्वसवर्णदीर्घः इत्यनेन प्रथमयोः पूर्वसवर्णः इत्यनेन पूर्वसवर्णदीर्घः भवति गौरीस्, पुल्लिङ्गत्वाभावात् न पुन् भवति, अन्यथा गौरीन् इति भवति स्म, परन्तु सस्य रुत्तविसर्गे सति गौरीः इत्येव प्रयोगः भवति। तद्वत् एतेषामपि कर्त्री-दण्डिनी वाणी नदी एतेषामपि सर्वाणि रूपाणि गौरीशब्दवदेव तत्र द्रष्टव्यानि इति भावः। समीचीनम्। इदानीम् ईकारान्तानां शब्दानां मुख्या काचित् व्यवस्था अस्माभिः पठिता, नाम मुख्या व्यवस्था तु तत्र पठिता, परन्तु अधुना तत्र तन्नाम ईकारान्तेषु एव शब्देषु केषुचित् अन्येषु केचन विशेषाः सन्ति, तेषां विशेषान् अग्रे कथयन् अस्ति ग्रन्थकारः। समीचीनं। कथयति, किं कथयति पश्यन्तु, व्याख्यातारमादौ पश्यन्तु, ततः मूलं प्रति आगच्छामः। कथयति सख्यशिश्वीति भाषायाम् इति सखिशब्दात् ङीषि स्त्रीप्रत्ययप्रकरणे अस्माभिः सूत्रमिदं पठिष्यते। किं सख्यशिश्वीति भाषायाम् इति। किं कथयति, सखिशब्दात् ङीषि नाम ङीष् प्रत्ययो भवति। कथयति यस्येति च इति इकारलोपे, यस्य च इत्यनेन इकारस्य लोपः भवति। का स्थितिः जायते, सखी ई, यस्य च इत्यनेन इकारस्य लोपे सख ई सखी, सखी शब्दः नाम सखी शब्दः सिद्धः भवति। सखी अपि च ह्रस्व इकारान्तः शब्दः सखी इति, सः तद्विषये तु अस्माभिः पुल्लिङ्गप्रकरणे सखा सखायो सखायः सखायं सखायो सखीन् इत्यादीनि रूपाणि विस्तरेण साधितानि। समीचीनं। ततः कथयति इकारलोपे सखी शब्दः। कथयति तस्य अनङ्सौ इत्यनङ्, अनङम् इति पाठः जातः अस्ति, परन्तु अनङ् इत्येव तत्र भाव्यम्। अनङ्सौ इत्यनेन अनङ् भवति। कथयति नाम तस्य अनङ्सौ इति अनङ् सख्युरसम्बुद्धौ इति णिद्वत्वं चाशङ्कते, एवं खलु। कथयति मूले पश्यन्तु, शङ्कते किं किं कथयित्वा शङ्कते, तत्र व्याख्याता इङ्गितं करोति। प्रातिपदिके इति विभक्तौ लिङ्गविशिष्टाग्रहणं, मूले पश्यन्तु। प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणात् अनङि णिद्वद्भावे च प्राप्ते विभक्तौ तत्र अनङस्य णिद्वद्भावः च प्राप्तः वर्तते। वस्तुतः अनङादेशः णिद्वद्भावश्च, अनङादेशः तत्र केन भवति चेत् अनङ्सौ इत्यनेन खलु भवति। अपि च णिद्वद्भावः अस्माभिः केन पठितः, सखिशब्दसन्दर्भे सख्युरसम्बुद्धौ इत्यनेन पठितः।
परन्तु इदं कार्यद्वयमपि अत्र नापेक्षितं वर्तते। अनङ्सौ इत्यनेन अनङपि नापेक्षितः, सख्युरसम्बुद्धौ इत्यनेन अणितवद्भावः अपि नापेक्षितः। अन्यथा स्त्रीलिङ्गे अपि सखा सखायौ सखायः इत्यादीनि अनिष्टानि रूपाणि भविष्यन्ति। तानि इमानि अनिष्टानि रूपाणि तु यथा न लभ्येरन् तदर्थं तत्र कश्चन उपायः वक्तव्यः। यतः अनिष्टानां रूपाणां सम्प्राप्तिः अनङादेशे अपि च अणितवद्भावे सति लप्स्यते। अर्थात् पुल्लिङ्गवदेव सखा सखायौ सखायः इत्यादीनि रूपाणि यत्र लप्स्यन्ते। वस्तुतः रूपाणि कानि? रूपाणि गौरीशब्दवदेव अपेक्षितानि। सखी सख्यौ सख्यः स्त्रीलिङ्गे गौरीशब्दवदेव रूपाणि अपेक्षितानि, परन्तु प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति परिभाषा अस्माभिः पूर्वं पठिता। तां परिभाषां पुरस्कृत्य यदि पश्यामः तर्हि तु प्रकृते सखिशब्दग्रहणे स्त्रीलिङ्गे विद्यमानस्यापि ग्रहणात् सखिशब्दं निमित्तीकृत्य यानि कार्याणि अनङादेशः अणितवद्भावादिकञ्च इत्यादीनि यानि कार्याणि पठितानि तानि अत्रापि प्रवर्तेरन्, परन्तु तेषां प्रवृत्तिः अत्र नापेक्षिता। तर्हि किं कर्तव्यं? तर्हि तादृशं वचनं किञ्चन वक्तव्यं येन अत्र लिङ्गविशिष्टपरिभाषा कारणात् यानि अनिष्टानि कार्याणि प्राप्नुवन्ति वर्तन्ते तानि कार्याणि नैव प्राप्येरन् इति। व्याख्याता कथयति तर्हि तद्वचनम् उच्यते किं? विभक्तौ लिङ्गविशिष्टाग्रहणं, मूले पश्यन्तु, विभक्तौ लिङ्गविशिष्टाग्रहणम् इति। एषा काचित् परिभाषा वर्तते। अस्याः अर्थः कः? नाम विभक्तिः यदा परतः भवति तदा लिङ्गविशिष्टस्य अग्रहणं, तदा प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणमिति न प्रवर्तते इति भावः। सम्यक् व्याख्याता कथयति, युवोरनाकौ इत्यत्र ज्ञाप्रातिपदिकात् इत्यत्र च भाष्ये, नाम इति सूत्रद्वये भाष्ये इयं परिभाषा पठिता, नाम एषा परिभाषा तत्र पठ्यते इति भावः। ततः कथितं विभक्तिनिमित्तके कार्ये, नाम परिभाषायाः अर्थं बोधयन् अस्ति। विभक्तिनिमित्तके कार्ये नाम विभक्तिनिमित्तीकृत्य यत्किमपि कार्यं कर्तव्यं भवति। अनङ्सौ सुप्रत्ययः परतः अपेक्षितः, तदा एव अनङादेशं करोति। सुः कः? काचित् विभक्तिः सः। सख्युरसम्बुद्धौ सर्वनामस्थानप्रत्यये परतः सखिशब्दः, नाम सखिशब्दात् परतः सर्वनामस्थानसंज्ञकः यः वर्तते तस्य अणितवद्भावः भवति। एवं खलु अत्रापि विभक्तिः परतः अपेक्षिता। यथा सर्वनामस्थानसंज्ञा पञ्चानां भवति, तेषां विभक्तिः संज्ञा वर्तते एव खलु, विभक्तिरिति संज्ञा अस्ति एव खलु। सम्यक् तदेव उक्तं, विभक्तिनिमित्तके कार्ये कर्तव्ये, नाम विभक्तिनिमित्तकं यत् कार्यं तस्मिन् कार्ये कर्तव्ये प्रातिपदिकग्रहणे लिङ्गविशिष्टस्य ग्रहणं नास्ति इत्यर्थः। नाम प्रातिपदिकग्रहणे लिङ्गविशिष्टस्य ग्रहणम् इति न भवति इति। तेन किं? तेन सखिशब्देन, तत्र सखिशब्दं निमित्तीकृत्य यानि कार्याणि तत्र सम्भवन्ति पुल्लिङ्गे, तानि कार्याणि स्त्रीलिङ्गे न भवन्ति इति भावः। नाम प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् अत्र विभक्तिनिमित्तिके कार्ये कर्तव्ये न प्रवर्तते। तेन कथयति, तदेव कथयति तथा च अणिद्वत्वञ्च न भवति इति भावः। नाम अनङादेशः अणिद्वद्भावश्च इत्येतत् कार्यद्वयम् अत्र न भवति इति भावः। समीचीनम्। एवं खलु। तेन किं? तेन सखीशब्दस्य यथा गौरीशब्दस्य रूपाणि यथा साधितानि तद्वदेव रूपाणि सखीशब्दस्यापि भविष्यन्ति इति। एवं खलु कथयति, सखी इति ङन्तत्वात् सुलोपः। ङत्र सख्यशिश्विति भाषायाम् इत्यनेन सूत्रेण तत्र ङीष् अस्ति एव, अतः ङन्तता ङन्तत्वम् अस्य शब्दस्य वर्तते एव इति कृत्वा अत्र सखी इत्यस्मात् परतः विद्यमानस्य सुप्रत्ययस्य प्रथमाविभक्तेः एकवचने लोपः भवति। समीचीनं। सख्यौ सख्यः, द्विवचने गौर्यौ इति वद्रूपं भवति सख्यौ, बहुवचने गौर्यः इति वद्रूपं भवति सख्यः। व्याख्याता कथयति, सख्य इत्यादि इति गौरीवदेव रूपाणि इत्यर्थः। यथा गौरीशब्दस्य रूपाणि तद्वदत्रापि रूपाणि भवन्ति।
मूले उक्तमपि इत्यादि गौरीवत्। अतः सखी सख्यौ सख्यः, हे सखी हे सख्यौ हे सख्यः, सखीं सख्यौ सखीः, सख्या सखीभ्यां सखीभिः, सख्यै सखीभ्यां सखीभ्यः, सख्याः, एवं खलु। सखीभ्यां सखीभ्यः, सख्याः सख्योः सखीनां, सख्यां सख्योः सखीषु इत्येवं रीत्या अत्र सर्वाणि रूपाणि अस्माभिः ज्ञातव्यानि। सम्यक्। वाणी नदी इत्यादीनां च रूपाणि अस्माभिः पूर्वमेव दृष्टानि। तत्र नास्ति भेदः। यथा गौरीशब्दस्य रूपाणि तद्वत् तस्यापि शब्दस्य रूपाणि अत्र अस्माभिः अवगन्तव्यानि। सम्यक्। इदानीं नाम सखी इत्यस्मिन् शब्दे केचन विशेषः नाम सैद्धान्तिकाः विशेषाः आसन्। रूपसिद्धिगतविशेषास्तु नासन्, सैद्धान्तिकाः विशेषाः आसन्। तेषां सैद्धान्तिकानां विषयाणाम् अत्र प्रतिपादनं व्याख्यात्रा कृतम्। इदानीम् अन्येपि केचन शब्दाः वर्तन्ते ईकारान्ताः। तेषु अपि शब्देषु तत्र सैद्धान्तिक्यः चर्चाः काश्चन वर्तन्ते। रूपभेदः अपि क्वचित् वर्तते। तस्य रूपभेदस्य विषये अग्रे इदानीं पुनः केचन विशेषाः तत्र सन्ति उच्यमानाः। तत्र कथयति अग्रे व्याख्याता कथयति नाम अग्रिमशब्दस्य विचारे तत्र अस्मान् प्रवेशयन् अस्ति। किं कथयति चेत् लक्षेर्मुट्च, लक्ष्मीशब्दविषये अग्रे विशेषः उच्यमानः अस्ति। लक्षेर्मुट्च इति लक्षधातोः ई प्रत्यये। लक्ष्मीशब्दस्य सन्दर्भे पूर्वमपि अतिलक्ष्मीः इत्यादिषु अस्माभिः किञ्चित् श्रुतम् आसीत्, भवन्तः स्मरेयुः। पुनः कथयन् लक्षेर्मुट्च इति लक्षधातोः ई प्रत्यये मुडागमे लक्ष्मीशब्दः, एवं खलु। अणादिकः प्रत्ययः भवति। लक्षेर्मुट्च इत्यनेन लक्षधातोः ई इति प्रत्ययः, लक्ष इत्यस्य च मुडागमः अर्थात् म इति आगत्य अन्ते तिष्ठति, एवं खलु। ततः लक्ष्मी इति रूपं सिद्धं भवति। कथयति तस्य विशेषणाः अङ्यन्तत्वादिति मूले पश्यन्तु। उक्तं खलु मूले अङ्यन्तत्वान्न सुलोपः, नाम अत्र ङी प्रत्ययः अन्ते नास्ति इति कृत्वा सुलोपः अपि अत्र न भवति इति भावः। सोर्लोपः अपि अत्र न प्रवर्तते। अतः लक्ष्मीः इत्येव रूपं तत्र भवति इति आशयः। समीचीनं। ततः तत्र मूले लक्ष्मीः इति रूपं प्रदत्तम्। अग्रे व्याख्याता कथयति कञ्चन विशेषम् इतोपि कथयन् अस्ति। किं कथयति चेत् कृतिकारादत्तिनः इति ङेषि तु सुलोपो न भवति। कृतिकारादत्तिनः इत्यनेन तत्र ङीष् यदि क्रियते, इदं च वार्तिकम् अस्माभिः अग्रे पठिष्यते क्व स्त्रीप्रत्ययप्रकरणेषु। यदि एतेन तत्र ङीष् क्रियेत लक्ष्मी इति शब्दात् ईकारान्तात्, तर्हि लक्ष्मी ई इत्यवस्थायां पुनः लक्ष्मी इत्येव सिद्ध्यति। तदा तु सुलोपः भवत्येव, तदा सुलोपः तत्र भवत्येव, तथा लक्ष्मी इत्येव रूपं भवति। परन्तु तदेव सुलोपयुक्तं रूपं लक्ष्मी इति अत्यल्पतया व्यवह्रियते। सिद्ध्यति न सिद्ध्यति इति नास्ति, परन्तु व्यवहारे नास्ति। व्यवहारे तु तत्र प्रथमाविभक्तेः एकवचने लक्ष्मीः इत्येव प्रयोगः भवति। समीचीनम्। अग्रे कथयति शेषं गौरीवदिति भावः, गौरीवत् इति मूले उक्तं। नाम गौरीशब्दस्य यथा रूपाणि अस्माभिः दृष्टानि तद्वदेव अत्र अपि अन्यान्यपि रूपाणि अत्र अस्माभिः तद्वदेव अवगन्तव्यानि इति तत्र उक्तम्। कथयति अम्बार्थेत्यादिकार्यम् इति इत्यर्थः। अर्थात् तदेव
नदी संज्ञाम् आश्रित्य यानि कार्याणि प्रवर्तन्ते कानि कानि अम्बार्थनद्योर्ह्रस्वः आण्नद्याः ह्रस्वनद्यापो नुटुगे रामनद्यां नीभ्यः इत्यादीनि इति बहवः। तर्हि कथं रूपाणि? लक्ष्मीः, लक्ष्म्यौ, लक्ष्म्यः प्रथम सम्बोधने हे लक्ष्मि, हे लक्ष्म्यौ, हे लक्ष्म्यः। यतः नदीसंज्ञा अस्ति अतः अम्बार्थनद्योर्ह्रस्वः इत्यनेन सम्बोधने ह्रस्वः भवति। एङ् ह्रस्वा सम्बुद्धेः इत्यनेन च सम्बुद्धिसंज्ञकस्य सोर्लोपोऽपि भवति। समीचीनं। लक्ष्मीं, लक्ष्म्यौ, लक्ष्म्यः इति द्वितीया, लक्ष्म्या, लक्ष्मीभ्यां, लक्ष्मीभिः इति तृतीया, लक्ष्मीभ्यः क्षन्तव्यः, लक्ष्म्यै, लक्ष्मीभ्यां, लक्ष्मीभ्यः पञ्चमी, पञ्चम्यां तत्र एवं भवन्ति, लक्ष्म्याः, लक्ष्मीभ्यां, लक्ष्मीभ्यः षष्ठी, लक्ष्म्याः, लक्ष्मीभ्यां, लक्ष्मीभ्यः सप्तमी, लक्ष्म्यां, लक्ष्म्योः नैव षष्ठी, लक्ष्म्याः, लक्ष्म्योः, लक्ष्मीणां सप्तमी, तत्र लक्ष्म्यां, लक्ष्म्योः, लक्ष्मीषु इत्येवं रीत्या तत्र रूपाणि भवन्ति। अम्बार्थेत्यादि कार्यमित्यर्थः। तानि कार्याणि तस्यां विभक्तौ अस्माभिः पूर्वं कृतानि एव विस्तरेण। सम्यक् कथयति व्याख्याता अग्रे इङ्गितं करोति। किं कथयति? एवं तरीतन्त्र्यादयः, मूले उक्तं खलु एवं तरीतन्त्र्यादयः इति। तत्र तरी शब्दः एकः वर्तते, एवं किल? तन्त्री इति च कश्चन शब्दः वर्तते। तेऽपि शब्दाः लक्ष्मीशब्दवदेव भवन्ति इति भावः। तत्र कथयन्नस्ति, व्याख्याता कथयन्नस्ति, पश्यन्तु। अवितृस्तृतन्त्रिभ्य ईः इति औणादिकं किञ्चन सूत्रं कथयति। इति ई प्रत्यये तरीः, स्तरीः, तन्त्रीः इत्यादि एवं खलु। तृधातोः ई प्रत्ययः कृतः, धातोः गुणः भवति तर ई, तरी। तत्रापि अङ्यन्तत्वात् सुलोपः न भवति। तरीः, तर्यौ, तर्यः इत्यादीनि रूपाणि तत्र सिद्ध्यन्ति। समीचीनम्। एवमेव स्तृ इति धातुः वर्तते। स्तृ धातोः अपि औणादिकः ई प्रत्ययः भवति एतेनैव सूत्रेण। केन? अवितृस्तृतन्त्रिभ्य ईः इत्यनेन। अतः स्तृ ई धातोः गुणः स्तर् ई, स्तरी अङ्यन्तत्वात् तत्र सोर्लोपः न भवति। अतः स्तरीः, स्तर्यौ, स्तर्यः इत्यादीनि रूपाणि लक्ष्मी इति शब्दवदेव भवन्ति। ततः तन्त्रीः इति तत्र तन्त्रि इत्यस्मात् ई प्रत्ययः भवति। तन्त्री इति शब्दः सिद्धः भवति। ततः सुप्रत्यये परतः तन्त्रीः इति रूपं भवति। तत्रैव व्याख्याता कथयन्नस्ति अत्रापि अङ्यन्तत्वान्न सुलोपः। नाम एते द्वित्राः शब्दाः अस्माभिः ये केपि अत्र पठिताः, येषु शब्देषु येषां शब्दानाम् अन्ते अपि तत्र नाम ङी प्रत्ययः न भवति इति कृत्वा तत्र अङ्यन्तत्वात् नाम हल्याभ्यो दीर्घात् सुदिस्पृक्तं हल् इत्यनेन सूत्रेण सोर्लोपः अपि अत्र न भवति इति भावः। समीचीनम्। अग्रे च तत्र उक्तं कृतिकारादक्तिनः इति ङीषि तु सुलोपः। नाम कृतिकारादक्तिनः इत्यनेन तदिदं वार्तिकम् अग्रे पठिष्यते स्त्रीप्रत्ययप्रकरणे। तेन यदि ङीष् क्रियेत तर्हि तु तरी, स्तरी, तन्त्री इत्यादिषु तत्र सोर्लोपः भविष्यत्येव इति अपि कश्चन पक्षः तत्र उक्तः। तर्हि प्रथमाविभक्तेः एकवचने तरीः, स्तरीः, तन्त्रीः इत्यादयः प्रयोगाः भवन्ति स्त्रीलिङ्गे। शेषं गौरीवत् इत्युक्तं। नाम अन्यानि रूपाणि तु अत्र यथा गौरी इत्यस्य शब्दस्य रूपाणि साधितानि तद्वदेव अत्रापि अन्यानि रूपाणि अस्माभिः ज्ञेयानि इति भावः। समीचीनम्।
विशेषेण तत्र तरीः, स्तरीः, तन्त्रीः इत्यादीनां शब्दानाम् अर्थज्ञानाय अस्माभिः कोशः अपि तत्र सकृत् द्रष्टव्यः। तन्त्रीः इत्यस्य तु अर्थं भवन्तः जानीयुः एव। नाम तत्र सूत्रविशेषेण निर्मिता काचित् कृशा रज्जुरिव यस्यां वस्त्राणि शोषयामः तन्त्रीः इत्युच्यते। सा वस्त्रस्यापि भवितुम् अर्हति, लौहस्यापि भवितुम् अर्हति, धातुविशेषस्यापि भवितुम् अर्हति। स्तरीः इति तु तत्र स्त्रीलिङ्गे अस्य शब्दस्य अर्थः धूमः इत्यपि दृश्यते कोशेषु। तरीः इत्यपि वर्तते, तरीः इत्यस्य नौका इति अर्थः वर्तते। सम्यक्। एवञ्च एते केचन शब्दाः तादृशाः उक्ताः यत्र अन्यं तत्त्वात् प्रथमाविभक्तेः एकवचने सोर्लोपः न भवति। अतः गौरी नदी इत्यादि शब्दानाम् अपेक्षया अत्र प्रथमाविभक्तेः एकवचने एव केवलः व्यत्यासः भवति, अन्यत्र तु सर्वाणि रूपाणि समानान्येव इति भावः इति तत्र अस्माभिः पठितम्। समीचीनम्। ततः तत्र अग्रे इदानीं पुनः कश्चन ईकारान्त स्त्रीलिङ्गः शब्दः वर्तते। यस्मिन् शब्दे कश्चन विशेषः वर्तते, कानिचन विशिष्टानि कार्याणि गौरी नदी इत्यादीनाम् अपेक्षया अधिकानि तत्र वर्तन्ते। अतः तस्य शब्दस्य विषये अधुना अग्रे उच्यमानं वर्तते। व्याख्याता तत्र इङ्गितं करोति स्त्री इति। स्त्री इति कश्चन शब्दः वर्तते। तत्र कथयति, किं कथयति पश्यन्तु। नाम स्त्रीशब्दस्य सिद्धिं कथयति मूलतः। कः व्याख्याता कथयति स्त्यै शब्दसङ्घातयोः इति। स्त्यै इति धातुः भवति, शब्दसङ्घातार्थे अयं धातुः भवति। तत्र स्त्यायतः द्विवचनस्य क्रियापदं भवति। स्त्यायतः, स्त्यायति, स्त्यायतः, स्त्यायन्ति, प्रायः एवं क्रियापदानि भवन्ति द्विवचने। स्त्यायतः कोऽर्थः? सङ्गते भवतः, शब्दसङ्घातयोः इति अर्थः खलु। अतः सङ्गते भवतः धातूनाम् अनेकार्थत्वात् सङ्गतार्थोऽपि स्वीकर्तुं शक्यते। अस्यां के सङ्गते भवतः इत्येतत् शुक्रशोणिते। शुक्रः अर्थात् पुरुषस्य शुक्रः, शोणितं रक्तं च तस्याः स्वकीयस्य शरीरस्य रजः, ययोः मेलनेन तत्र सन्ततेः उत्पत्तिः जायते। अतः सङ्गते भवतः अस्यां शुक्रशोणिते इति स्त्री, सा स्त्री भवति। एवं खलु कथयति स्त्यायतेः ड्रट्, नाम अवणादिकः ड्रट् इति प्रत्ययः भवति। कस्मात् धातोः? स्त्यै इति धातोः। का स्थितिः जायते? स्त्यै ड्रट्। ड्रटः तत्र र अवशिष्यते। कथयति अग्रे डटौ इतौ, नाम डकारस्य इति संज्ञा भवति चुडु इत्यनेन, टकारस्यापि इति संज्ञा भवति हलन्त्यम् इत्यनेन। समीचीनम्। अतः तत्र र एव अवशिष्यते। का स्थितिः जायते? स्त्यै र। अग्रे कथयति डित्तु सामर्थ्यात् अभस्यापि टेर्लोपः। नाम अयं न्यायः अग्रे पठिष्यते अस्माभिः। नाम ड्रट् डित् कृतः, अयं न स्वादिः। समीचीनम्। अतः स्त्यै इत्यस्य भसंज्ञा न भवति। भसंज्ञा नास्ति चेत् टेः इत्यनेन सूत्रेण टेर्लोपः न भवति। तथापि डित्करणं कृतं तर्हि टेः इत्यस्य सूत्रस्य एव प्रवृत्तिर्नास्ति, तर्हि डित्करणं व्यर्थं खलु। व्यर्थं स ज्ञापयति यत् अभस्यापि टेः लोपः अत्र भवति। इदम् अग्रे विस्तरेण ज्ञास्यते, पठिष्यते, विशिष्य तिङन्तेषु तु टेः इत्यादीनां सूत्राणाम् अत्र ज्ञानं किञ्चित् अपेक्षितं भवति। तानि सूत्राणि अस्माभिः सर्वाणि अपि अग्रे पठिष्यन्ते। अस्तु, यद्यपि टेः इत्यनेन अत्र लोपः न क्रियते, अतः तस्य कृते भसंज्ञकः अपेक्षितः भवति, यस्य टेः लोपः कर्तव्यः। अत्र तु भसंज्ञा न, अत्र तु ड्रट् इति औणादिकः सूत्रः। औणादिकं सूत्रम् औणादिसूत्राणां च
कृतसंज्ञा भवति कृदन्तत्वात् प्रकृते अस्य स्वादित्वाभावात् अस्मात् पूर्वं विद्यमानस्य तत्र भसंज्ञा न भवति। एवं खलु स्वादिः यदि अभविष्यदपि अयं ड्रट् तथापि न भवति स्म। कुतः? यतः र प्रत्ययः नाम ड्रटः अवशिष्टः यः र सः अजादिर्नास्ति यजादिर्नास्ति। अतः समीचीनम्। अतः टेर् लोपे सति तर्हि स्त्यै इत्यत्र टी भागः कः? ऐ, तस्य लोपः भवति। किम् अवशिष्यते? स्त, स त र स्त्र इति जायते। एवं खलु टेर् लोपः। लोपो विवर्वलिति यलोपः। एवमेव सत्यं सत्यं यकारोपि अस्ति खलु। ऐकारस्यैव लोपः जातः डित्तुसामर्थ्यात् अभस्यापि टेर् लोपः इति वचनेन। अतः स्तय र स्तय र इति स्थितिः तत्र लब्धा भवति। स्तय र इत्यवस्थायां लोपो विवर्वलि इत्यनेन यकारस्य लोपः भवति। स्त र स्त्र इति आगच्छति। स्त्र इति शब्दः यः लब्धः वर्तते सः तत्र टित् वर्तते। यतः टिदन्तः वर्तते इति कृत्वा टिड्ढाणय द्वयसजतग्नहि मात्र च तय प्रटिङ्गं कुर्पः इत्यनेन सूत्रेण नी भवति। स्त्र इ इत्यवस्थायां यस्य इति इत्यनेन स्त्र इत्यत्र विद्यमानः यः अकारः तस्य लोपः भवति। स्त्र इ स्त्री इति शब्दः ज्ञन्तः अत्र सिद्धः भवति। सम्यक्। ततः प्रथमाविभक्तेः एकवचनविवक्षायां सुप्रत्ययः भवति। स्त्री सु कथयति व्याख्याता अग्रे हल्ङ्यादिना इति भावः, हल्ङ्याद्लोपः इति भावः। नाम हल्ङ्याभ्यो दीर्घात् सुदिस्पृक्तं हल् इत्यनेन सूत्रेण अत्र सोर्लोपः भवति। स्त्री इत्येव तत्र प्रयोगः सिद्धः भवति इति भावः। समीचीनम्। ततः तत्र द्विवचने यथा गौर्यौ इति साधितं तद्वत् नैव तत्र अस्ति विशेषः। तत्र गौर्यौ इति वचनरूपं भवति, तत्र विशेषः अस्ति, अग्रे कथयिष्यते। प्रथमा द्विवचनं बहुवचनं च सम्बोधनद्विवचनं बहुवचनं च समानमेव इति कृत्वा सम्बोधने एकवचनस्य रूपम् आदौ कथयन्नस्ति मूले। हे स्त्री, व्याख्यातापि तत्र इङ्गितं कुर्वन् अस्ति। हे स्त्री कथयति अम्बार्थिति ह्रस्वः। यथा ईकारान्तः एषः शब्दः वर्तते, स्त्रीलिङ्गे अपि वर्तते इति कृत्वा नदीसंज्ञा अस्ति एव। नदीसंज्ञा अस्ति चेत् अम्बार्थनद्योर्ह्रस्वः इत्यनेन सूत्रेण ह्रस्वः भवति। अतः हे स्त्री इति सम्बोधने रूपं सिद्धं भवति। समीचीनम्। आम्, प्रथमाद्विवचने बहुवचने सम्बोधनप्रथमाद्विवचने बहुवचने च अस्ति कश्चन विशेषः, स तु अग्रे वक्ष्यते। तदेव कथयितुम् आरब्धवान् व्याख्याता। कथयति स्त्री औ इति स्थिते कथयति अधात्विकारत्वात्। नाम तत्र विद्यमानः यः ईकारः वर्तते सः धातुस्थः नास्ति। कुतः अपेक्षितः धातुस्थः? यतः इयङादेशः अपेक्षितः। स्त्र्यौ इति रूपं न भवति, स्त्रियौ इति रूपं भवति। समीचीनम्। इयङादेशः अपेक्षितः, स च इयङादेशः अत्र यः ईकारः वर्तते सः धातोः अवयवभूतः ईकारः नास्ति, येन अजिष्णुधातुभ्रुवाङ्योर्योम् इत्यनेन सूत्रेण तत्र इयङादेशः स्यात्। अतः इयङादेशः अप्राप्तः। तदेव व्याख्याता कथयन्नस्ति अधात्विकारत्वात् अजिष्णुधातु इति इयङप्राप्ते, इयङि अप्राप्ते, नाम अत्र इयङ न प्राप्नोति, इयङः अप्राप्तिः वर्तते। अपेक्षितस्तु वर्तते, परन्तु इयम् अपेक्षितः। तर्हि किं कर्तव्यं? तर्हि वचनं किञ्चन तादृशम् आरब्धव्यं येन अत्र इयङः प्रवृत्तिः स्यात्। तर्हि तत्र विशिष्य वचनं तत्र आरभ्यते। वचनं च भवति एवं स्त्रियाः इत्यस्ति। स्त्रियाः इति तत्र
षष्ठाध्यायस्य चतुर्थपादस्य ऊनाशीतितमं सूत्रं भवति। नवसप्ततितमं सूत्रं भवति। समीचीनम्। तत्र कथयति मूले नाम सूत्रार्थः कथयिष्यते। ततः पूर्वमत्र किं किम् अनुवर्तते तदस्ति उच्यमानं। व्याख्यात्र उच्यते अचिष्णुधातुः इत्यतः अचीति इयङ् इति च अनुवर्तते। तस्मात् अचि इत्यस्य पदस्य अनुवर्तनं भवति, इयङ् इत्यस्य च अनुवर्तनं भवति। उमङः तु न भवति, यतोहि स्त्रीशब्दः ईकारान्तः उकारान्तः नास्ति, अतः असम्भवात् तस्य अनुवर्तनं न भवति। कथयति तदाह स्त्रीशब्दस्य इत्यादिना मूले पश्यन्तु। अपि च अङ्गाधिकारे इदं सूत्रं वर्तते इत्यपि स्मर्तव्यं। षष्ठाध्यायस्य चतुर्थपादस्य प्रथमसूत्रादारभ्य अङ्गस्य इति अधिकारः आरभ्यते। अतः सूत्रार्थं मूले पश्यन्तु। स्त्रीशब्दस्य इयं स्यात् अजादौ प्रत्यये परे। नाम स्त्रीशब्दः यः वर्तते तस्य ईकारस्य स्थाने इयङादेशः भवति। यदा अजादिः प्रत्ययः परतः भवति तदा। समीचीनम्। तर्हि तत्र कथयति स्त्री औ इति स्थितिः अस्ति खलु। इयङादेशः जातः, इयङः ईय इति अवशिष्यते इति अस्माभिः पूर्वमेव स्पष्टीकृतः वर्तते विषयः। अतः स्त्री इय ईकारस्य इयङादेशः क्षन्तव्यः। स्त्री औ इत्यवस्थायाम् ईकारस्य इयङादेशः स्त्री इय औ स्त्रियौ मेलनेन स्त्रियौ इति रूपं सिद्धं भवति। बहुवचने अपि एवमेव। जस् प्रत्ययः भवति, तस्य अस् अवशिष्यते, परतः अजादिः विभक्तिः एव एषा वर्तते, अस्याः आदौ अच वर्तते एव। अतः इयङादेशे सति स्त्रियः इति रूपं सिद्धं भवति विभक्तिकार्यं विधाय। समीचीनं। सम्बोधने अपि हे स्त्रियौ हे स्त्रियः इत्येवं द्विवचने बहुवचने च रूपे भवतः। समीचीनं। तत्र कथयति औजसोः रूपम् अर्थात् औ अर्थात् प्रथमाविभक्तेः द्विवचने, प्रथमाविभक्तेः बहुवचने, सम्बोधनप्रथमाविभक्तेः द्विवचने, सम्बोधनप्रथमाविभक्तेः च बहुवचने ये तद्रूपद्वयं भवति। किम् तत्र स्त्रियौ स्त्रियः। सम्यक्। ततः तत्र कथयति अग्रे अमिषसि च स्त्रियं स्त्रियः इति नित्यम् इयं प्राप्ते। नाम स्त्रियाः इत्यनेन नित्यतया इयं प्राप्तः आसीत्। नित्यतया इयं यदि स्यात् तर्हि स्त्रियं स्त्रियः इत्येव रूपं स्यात्। स्त्रीं स्त्रीः इति पक्षे यद्रूपं सिद्ध्यति तन्न स्यात्। अतः तत्र विकल्पार्थं सूत्रम् आरब्धं भवति, आरभ्यते। किं सूत्रं भवति एवं। कथं वांशसोः इति। गतसूत्रे स्त्रियाः इति षष्ठ्यन्तं पदमासीत्, षष्ठीविभक्तेः एकवचनान्तं, तदुक्तमेव। अग्रे इदं सूत्रं वर्तते वांशसोः। अस्मिन् सूत्रे प्रथमं पदं भवति वा, द्वितीयं पदं भवति अंशसोः इति। समीचीनं। तर्हि तत्र वा इति अव्ययपदं भवति। अंशसोः अंच शश्च अंशसौ तयोः अंशसोः व्याख्याता अपि कथयन् अस्ति वा अंशसोः इति छेदः। नाम एवं रीत्या अत्र छेदो भवति इति भावः। ततः कथयति स्त्रियाः इति इयम् इति चानुवर्तते। नाम प्रकृते स्त्रियाः इत्यस्मात् तत् षष्ठ्यन्तमनुवर्तते। अचिष्णुधातुपूर्वान् योर्यम् इत्यस्मात् सूत्रात् तत्र इयं च अनुवर्तते। ततः सूत्रार्थः तत्र उच्यते। कथयति तदाह अमिषसि च इत्यादिना मूले पश्यन्तु। अमिषसि च नाम द्वितीयाविभक्तेः एकवचनस्य एकवचनस्थं एकवचनम् अम् इति
अम् इत्याख्यः यः प्रत्ययः सः यदा परतः भवति तदा, अपि च शस् अर्थात् द्वितीयाविभक्तेः बहुवचनस्य शस् इति प्रत्ययः यदा परतः भवति तदा च कथयति अमिषसि चेत्यादिना कथयति तद् मूले उक्तमेव। अमिषसि च स्त्रियाः, नाम स्त्री इति शब्दस्य इयं वा स्यात्, नाम विकल्पेन इयं भवति। पक्षे पूर्वरूपं तथैव प्रवर्त्स्यते, बहुवचने च सवर्णदीर्घः तथैव प्रवर्त्स्यति इत्येव साधुप्रयोगः। अस्तु, प्रवर्त्स्यते इति न, अस्तु भवतु। ततः प्रयोगः तत्र मूले उच्यते। स्त्रियं कथयति व्याख्यातः, इयङि रूपं स्त्री अम् इत्यवस्थायाम् इयं पक्षे स्त्रि इय अं स्त्रियम् इति रूपं सिद्धं भवति। ततश्च स्त्रीं नाम यस्मिन् पक्षे इयं न भवति तस्मिन् पक्षे तु स्त्रीं नाम तदेव कथयति। इयम् अभावे अमिपूर्वः, नाम इयं यस्मिन् पक्षे न भवति तत्र इयङः अभावे अमिपूर्वः इत्यनेन पूर्वरूपं भवति। पूर्वरूपे सति स्त्रीम् इति रूपं वयं तत्र साधयामः। सम्यक्। द्विवचने स्त्रियौ इति च रूपं तत्र भवति। स्त्री औ इत्येव भवति। कथयति औटि रूपं, तत्र विकल्पः नास्ति, तत्र तु इयङादेशः भविष्यत्येव, अन्यथा स्त्र्यौ इति अनिष्टं स्यात्, गौर्यौ इतिवत्। अतः स्त्रियौ इति औटि रूपं सिद्धं भवति। बहुवचने तत्र मूले उक्तं स्त्रियः नाम द्वितीया बहुवचने, नाम इयङः पक्षे तत्र स्त्रियः इति रूपं भवति, इयङाभावपक्षे स्त्रीः इति रूपं भवति। कथयति व्याख्याता, शसि वांशसोः इति इयङि तदभावे च रूपं। वांशसो इत्यनेन इयङः पक्षे स्त्रियः इति रूपं भवति। प्रथमाविभक्तेः बहुवचनवत्, द्वितीयाविभक्तेः बहुवचने अपि रूपं भवति तदेव। तदभावे तु स्त्रीः इत्येव प्रयोगः तत्र भवति। एवं खलु, बहुवचने स्त्रीः इत्येव तत्र भवति, यतः पूर्वसवर्णदीर्घः भविष्यति। पूर्वसवर्णदीर्घे सति स्त्रीस् इत्यवस्थायां सस्य ऋत्वविसर्गे सति तत्र स्त्रीः इति गौरीः इति वद् रूपं तत्र भवति। सम्यक्। इति द्वितीया विभक्तिः अपि सम्पन्ना। ततः अग्रे कथयति तृतीया विभक्तेः एकवचनस्य रूपं कथयति। किं? स्त्रिया इति। तत्र स्त्री इति शब्दात् टा प्रत्ययः भवति। अजादिः विभक्तिः परतः वर्तते, अतः स्त्रियाः इत्यनेन नित्यतया एव इयं भवति। अमिषसि एव विकल्पः, अन्यत्र तु अजादिविभक्तिः यत्र वर्तते तत्र नित्यतया इयं भवत्येव इति। अतः तत्र स्त्रिया स्त्रीभ्यां स्त्रीभिः इति रूपं भवति। टायाम् अर्थात् टा प्रत्यये परतः तत्र आ अवशिष्यते, इयङादेशे अस्ति, स्त्रिया इति रूपं तत्र सिद्धं भवति। समीचीनम्। ततः अग्रे कथयति ङसिङसोः आट् वृद्धिः इयं नैव, चतुर्थी विभक्तिः अस्ति खलु पुरतः, तदर्थं मूले उक्तं पश्यन्तु स्त्रियै इति। एवं खलु, स्त्रीशब्दात् ङे प्रत्ययः परतः भवति, तस्य ए अवशिष्यते, तत्र व्याख्यातः कथयति पश्यन्तु स्त्रियै इति। आण् इत्याट् ए इत्यस्य आडागमः भवति। एवं खलु, स्त्री आ ए वृद्धिः, आटश्च इत्यनेन वृद्धिः खलु भवति। स्त्री ऐ तदनन्तरम् इयङादेशः स्त्रिय ऐ स्त्रियै इति रूपं तत्र भवति। सम्यक्। तत्र द्विवचने स्त्रीभ्याम् इति रूपं भवति, बहुवचने स्त्रीभ्यः इति च रूपं भवति। सम्यक्। ततः पञ्चमी विभक्तेः एकवचनस्य रूपं मूले दत्तं वर्तते, स्त्रियाः इति। षष्ठ्यामपि तदेव रूपं भवति एकवचने। कथयति स्त्रियाः इति। कथयति ङसिङसोः आट् वृद्धिः इयम्, अर्थात् ङसि प्रत्यये परतः ङस् प्रत्यये परतः अस् इत्येव अवशिष्यते, स्त्री अस् इत्यवस्थायां
तस्य ङसः आडागमः भवति। स्त्री आ अस् वृद्धिः भवति, स्त्री आस्। तदनन्तरम् इयङादेशः स्त्रिय आस्, स्त्रियास् सस्यरूपविसर्गः सति स्त्रियाः इति प्रयोगः सिद्धः भवति। द्विवचने स्त्रीभ्याम् अर्थात् पञ्चमी द्विवचने, पञ्चमी बहुवचने स्त्रीभ्यः इत्येव प्रयोगः भवति। षष्ठी एकवचने तत्र स्त्रियाः इत्येव प्रयोगः, नाम पञ्चमी एकवचनवदेव। द्विवचनस्य रूपं मूले दत्तं, स्त्रियोः। व्याख्याता तत्र इङ्गितं करोति, स्त्रियोः इति कथयति। ओसि इयम्, ओसि परतः इयं भवति। सम्यक्। अतः स्त्रिय ओस्, स्त्रियोः इति सस्यरूपविसर्गः सति स्त्रियोः इति रूपं सिद्धं भवति। बहुवचनस्य क्रमः वर्तते, अतः व्याख्याता कथयति परत्वान् नुडिति। मूले पश्यन्तु, परत्वान् नुडु स्त्रीणां कथयति। आमि अर्थात् स्त्री आम् इत्यवस्थायाम्, अर्थात् स्त्रीशब्दात् आम् प्रत्ययः यदा परतः भवति तदा स्त्रियाः इति इयङं बाधित्वा, नाम स्त्रियाः इति सूत्रेण इयङादेशः यः प्राप्तः भवति तं प्रबाध्य परत्वान् नुट्, ह्रस्वनद्यापो नुट् इत्यनेन नुडेव भवति। अतः स्त्री नाम्, नाम इत्यनेन पर्जन्यवल्लक्षणप्रवृत्त्या दीर्घविधानेन अणत्वेन च स्त्रीणाम् इति रूपं सिद्धं भवति। तदेव कथयति व्याख्याता, कृते नुटि अजादिविभक्त्यभावां नेयम्, तत्र अजादिविभक्तिभावान् नय्यम् इति जातमस्ति, तत्र ने इति कुर्वन्तु, तत्र वृद्धिः न भवेत्। भावान् न इयं नेयम् इत्येव तत्र वक्तव्यं। सम्यक्। यदि भवतां पुस्तके अपि दोषः अस्ति, यदि नास्ति तर्हि तु क्लेशो नास्ति, अतः वृद्धेः प्रसङ्गः अत्र नास्ति। सम्यक्। अतः इयं न भवति, अतः स्त्रीणां, षष्ठीविभक्तेः बहुवचने स्त्रीणाम् इत्येव प्रयोगः तत्र भवति। समीचीनम्। सप्तमी विभक्तेः एकवचने कथयति स्त्रियाम् इति। मूले पश्यन्तु, उक्तं खलु स्त्रियां, तर्हि स्त्री ङी कथयति ङेराम्, अर्थात् ङेरां नद्यां निभ्यः इत्यनेन आमागमः भवति। स्त्री आम्, तस्य आडागमः अपि खलु। स्त्री आ आम् वृद्धिः, स्त्री आम्, यतः आडागमः यदि न स्यात् तर्हि नुट् स्यात् इति भावः। स्त्री आम् इत्यवस्थायां ततः इयम्, एवं खलु स्त्रियाः इत्यनेन सूत्रेण स्त्रिय आम्, स्त्रियाम् इति रूपं सिद्धं भवति। सम्यक्। द्विवचने स्त्रियोः, नाम षष्ठीद्विवचनवदेव ओसि इयङादेशे सति स्त्रियोः इति रूपं सिद्धं भवति। समीचीनं। ततः तत्र इयं नैव, बहुवचने स्त्रीसु, तत्र इयङः प्रसङ्गः एव नास्ति। स्त्रीसु इत्यवस्थायाम् आदेशप्रत्यययोः इत्यनेन तत्र षत्वं भवति, स्त्रीषु इति रूपं सिद्धं भवति। समीचीनम्। इति स्त्रीशब्दविषये, नाम स्त्री ईकारान्तस्त्रीलिङ्गः एव यः शब्दः, तस्य शब्दविषये इयङादेशविषयः कश्चन अत्र विशेषः सः उक्तः। अग्रे व्याख्याता किं कथयन्नस्ति तत् पश्यामः। कथयति अथ प्रसङ्गात् पुंसि नपुंसके च, नाम पुल्लिङ्गे नपुंसकलिङ्गे च स्त्रीशब्दस्य विशेषं दर्शयति। नाम प्रसङ्गवशात् यदि अयं शब्दः स्त्रीशब्दः पुल्लिङ्गतां प्राप्तवान् भवति, यथा पूर्वं त्रिशब्दविषये पठितं खलु अस्माभिः, तद्वत् नपुंसकलिङ्गतां च यदि प्राप्तवान् भवति अयं स्त्रीशब्दः, स्त्रीलिङ्गः यः शब्दः, तत्र कः विशेषः चेत् तत्र विद्यमानं विशेषम् अग्रे दर्शयन्नस्ति व्याख्याता। समीचीनम्। तत्र अस्ति विशेषः तस्मिन्, नाम स्त्रीशब्दः यदा पुल्लिङ्ग, नाम समासशक्तिकारणात् पुल्लिङ्ग, नाम पुल्लिङ्गे प्रविष्टः भवति अथवा नपुंसकलिङ्गे प्रविष्टः भवति, तर्हि तत्र केचन विशेषाः अत्र पुनः वक्ष्यन्ते ग्रन्थकारेण, व्याख्यात्रा च बोधयिष्यन्ते। तांश्च विशेषान् वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते, अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र
अजन्तस्त्रीलिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र 12 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।